व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुजिरे पुण्डरीके नृषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूया धनघमहिमा मानसे वागधीश कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संतशौर्यम् इति आमुकपटले सम्बद्ध समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुकपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। तत्रापि आर्हा दुगो कुच्छ संख्यापरिमाणार्थक इति सूत्रस्य विचारः प्रचलति। तत्र पूर्वदिने विचारस्संजातः यत् अत्र संख्याशब्दः भेदमात्रं कथयति। यच्च इशीकांतं यच्च अपरिमाणं तस्य सर्वस्य संख्या भेदमात्रं ब्रवीति। इशीकांत इति शब्दस्य अर्थः भवति अपचित परिमाणोपलक्षण। अत्र कैयटः एतस्य अर्थं वदति अपचित परिमाणोपलक्षणम् इशीकांतग्रहणम्। अत्र अपचित परिमाण इत्यस्य तात्पर्यम् अत्र एतद् विषये अत्र नागेशः कथयति तेन यत् अल्पपरिमाणं यच्च महापरिमाणं यच्च अपरिमाणरूपक्रियादि तत् सर्वं संख्याया गण्यते इत्येवम् अर्थं तस्य इशीकान्तलक्षणम् इत्यस्य तात्पर्यं भवति इशीकान्तम् एतस्य। तस्य तात्पर्यं तथैव कैयटः कथयति तेन अयम् अर्थः हिमवदादि महापरिमाणमपि संख्याया गण्यते सप्तकुलाचलाः अपचित परिमाणमपि। एतस्य तात्पर्यं त्रयः परिमाणवः अपचित परिमाणः अल्पपरिमाणवाचकः अर्थात् इशीकान्त शब्दः अल्पपरिमाणवाचकः भवति इति सम्यक्तया ज्ञातव्यं वर्तते। एवम् अपरिमाण इत्यस्य विषये अपरिमाणं नाम अमूर्तम् अपि आत्मादिगण्यते। एवम् उन्मान प्रमाणपरिमाणानि तत्र मूर्तद्रव्यविषयाणि भवन्ति। एवम् एतस्य विचारः सञ्जातः। परिमाणविषये यच्च परिमाणं तो परिमाण विषय कथयति तत्र द्रोणादि परिमाण द्रोणि परिमाणमपि संख्या गण्यते यथा द्वौ द्रोणौ द्वौ आढकौ एवं रूपेण तत्र गणना भवति संख्याया। तत्रायम् अर्थः द्रोण परिमाणमपि संख्याया परिगण्यते द्वौ द्रोणौ। अतः परिमाणग्रहणम् अत्र उपलक्षणं वर्तते संख्या परिच्छेद्यत्वात्। अत्र एतस्य विषये एका कारिका भवति दृष्टिप्रस्थ सुवर्णादि मूर्ति भेदाय कल्पते क्रिया भेदाय कालस्तु संख्या सर्वस्य भेदिका। दृष्टि प्रस्थ सुवर्णादि तत्र एतत् सर्वं मूर्ति भेदाय भवति। क्रियायाः भेदः कालेन गम्यते। भूतकालिकी क्रिया वर्तमानकालिकी क्रिया
भविष्यत काल की क्रिया एवं रूपेण, किंतु संख्या या वर्तते सर्वस्य भेदिका बहुते दृष्टि प्रस्थ सुवर्णादि मूर्ति भेदाय कल्पते क्रिया भेदाय कालस्तु संख्या सर्वस्य भेदिका। अत्र यह विचार भाष्यकारेण कथित सर्वतः मानमिति चातः परिमाणमिति, परिमाणं तु सर्वतः इत्युक्ते अत्र सर्वतः इत्युक्ते आरोहण आरोह परिणाहाभ्यां स्वगताभ्यां धान्यादि येन मीयते काष्ठादि मयेन तत्परिमाणं प्रस्थादिकमुच्यते। प्रस्थ इति पदेन आरोह परिणाहाभ्यां स्वगताभ्यां धान्यादि येन मीयते काष्ठमयेन पात्रेण तत्काष्ठमयं परिमाणं प्रस्थादिकमुच्यते। अधुनापि ग्रामक्षेत्रे तत्र काष्ठादिमयं पात्रं भवति येन धान्यानां मापः क्रियते। आधुनिककाले तत्र तत्पात्रं लौहनिर्मितमपि प्राप्यते, किन्तु पूर्वं काष्ठनिर्मितमेव आसीत्। अधुनापि क्वचित् क्वचित् तस्य प्रचारः व्यवहारश्च दृश्यते। एवं तस्य विषये प्रस्थादि शब्दस्य क्वचित् प्रस्थशब्दः क्वचित् कुडवशब्दः एवं पैलशब्दः एतेषां शब्दानां तादृशः प्रयोगः पूर्वमपि आसीत्। अधुना तु तत्र किलोन्मानं तत्र गृह्यते तेन रूपेण। तो एवं भिन्नसन्निवेशस्य हस्तादिनापि परिच्छेदः भवति, हस्तपरिमाणकं द्विहस्तपरिमाणकं त्रिहस्तपरिमाणकम् एवं रूपेण। एवं समानकृतगणं समानसन्निवेशप्रतिपादनार्थम् एते शब्दाः अत्र प्रस्थादिशब्दाः तत्र गृहीताः वर्तन्ते। किन्तु अत्र प्रश्नः वदति यत् प्रस्थ च समानाकृते न कुतश्चित् विशेषः कृते न च उन्मानतः न परिमाणतः न प्रमाणतः। तत्र प्रश्नः भवति उन्मानम् इति पदेन कस्य ग्रहणं भवति, परिमाणपदेन कस्य ग्रहणं भवति, प्रमाणपदेन कस्य ग्रहणं भवति इति विचार्य एव अत्र भाष्यकारः प्रश्नं कथयति। किं पुनः उन्मानं, किं परिमाणं, किं प्रमाणम्, एतद् विषये तत्र भाष्यकारः प्रतिपादयति ऊर्ध्वमानं किलोन्मानम्। ऊर्ध्वमानं अर्थात् ऊर्ध्वादिगवस्थितं परिच्छेदकम् उन्मानं यदुच्यते तत् किलोन्मानम् उच्यते। यदा अत्र आकाशं पृथ्वी तः एवं भूतं दूरं तिष्ठति एवं रूपेण तत्र परिमाणं वर्तते। तत्र ऊर्ध्वदिगवस्थितं परिच्छेदकम् उन्मानम् उच्यते। यथा हास्तिनम् उदकम् एवं तत्र पुरुषमानम् उदकम् एवं प्रमाणं तत्र उन्मानम् उच्यते। ऊर्ध्वं यन्मीयते तत् उन्मानम्, परिमाणं तु सर्वतः, सर्वतः मानमिति चातः परिमाणम्। सर्वतः मानं यत् भवति, सर्वस्य मानं यत् क्रियते, उन्मानविषये केषाञ्चित् कथनं वर्तते हस्त्यादे प्रमाणे एव अन्तर्भावात् तुलादण्डादु आरोप्येन द्रव्यान्तरपरिच्छिन्नगुरुत्वेन पलादिशब्दवाच्येन पाषाणादिना सुवर्णादेः गुरुत्वं मीयते तत् उन्मानं कथ्यते। तात्पर्यम् अत्र द्विविधम् आगतम्। कस्यचित् कथनं वर्तते ऊर्ध्वं मानम् उन्मानम् अर्थात्
हस्तादि परिमाणम यद वर्धते पुरुषादि परिमाणम यद वर्धते तत् उन्मानम कथ्यते, किंतु अन्येषां कथनम वर्धते तुलया यत् तोल्यते तन्मानम उन्मानम कथ्यते। अतएव कैयटः अन्यतु इमतम प्रस्तौति हस्त्यादेह प्रमाणे एव अंतर्भावात् तुला दंडौ दंडादु आरोप येन द्रव्यांतर प्रच्छिन्न गुरुत्वेन पलादि शब्दवाच्येन पाषाणादिना सुवर्णादेह गुरुत्वं नियते तत् उन्मानं कथ्यते तच्च ऊर्ध्वारोपणात् ऊर्ध्वम् उच्यते इति केषाञ्चित् कथनं वर्तते। तो एवम् अत्र उन्मान विषये मतद्वयम् अत्र तिष्ठति, किन्तु परि सर्वतः भावे वर्तते सर्वतो भावे वर्तते इति परिमाणम् सर्वतो मानम चातः परिमाणम् कुतः एतत् सर्वपरि परि सर्वतो भावे वर्तते परि इति सर्वतो भावे अतः सर्वतो मानम परिमाणम् कथ्यते तथा सर्वस्य मान विषये परिमाण शब्दस्य उल्लेखः जायते। प्रमाणं किं भवति आयामस्तु प्रमाणं स्यात् आयाम विवक्षायां प्रमाणम इत्येतत् भवति आयाम इत्युक्ते विस्तारः विस्तारः येन मीयते यथा तत्र काष्ठानां वस्त्रादीनां तत्प्राणं हस्तादि तच्च आयाम परिच्छेदित्वात् उपचारात् आयाम शब्देन उच्यते। अग्रे तावत् उच्यते तत्र संख्या बाह्या तु सर्वतः आतश्च सर्वतः सर्वतः संख्या बाह्या अर्थात् उन्मानादपि बाह्या संख्या वर्तते परिमाणादपि बाह्या संख्या वर्तते प्रमाणादपि संख्या बाह्या वर्तते अर्थात् एतेषु संख्यायाः अन्तर्भावः नास्ति संख्यायाः सर्वस्य भेदिकात्वात् आतस्य सर्वतः संख्या बाह्या तत्र भेदमात्रं ब्रवीत्येषा नैषा मानौ कुतश्चन एषा संख्याया सा भेदं कथयति अत्र एकः द्रोणः द्वौ द्रोणौ त्रयः द्रोणाः एकवितस्तिः द्विवितस्तिः त्रिवितस्तिः अत्र कति वितस्तयः परिमाणत्वेन अत्र गृहीताः एतद् विषये संख्या अत्र भेदिका भवति तो भेदमात्रं संख्या ब्रवीति नैषा मानं कुतश्चनः संख्या क्वचित् मानं न गृह्यते संख्याया मानं न गृह्यते संख्या मानस भेदिका भवति सर्वस्य मानस भेदिका भवति एवं एतद् विषये कश्चन विचारः नागेशेन कृतः वर्तते नागेश भट्टः अत्र नैषा मानं कुतश्च न इति भाष्यग्रन्थम् आधाय वदति यत् एषा संख्या कुतश्चित् सन्निवेशादेः न मानम् अपि तु निरपेक्षं मानम् इत्यस्य तात्पर्यं गृह्यते अनेन सन्निवेश निरपेक्षत्वसापेक्षत्वाभ्यां संख्या परिमाणयोः भेदः कथितः अनेन ग्रंथेन संख्यायाः सर्वबाह्यत्वोक्त्या तेषां अबाह्यत्वमपि परस्परं सूचितम् बाह्या सत्त्वेपि संख्या अबाह्या भवति सर्वस्य भेदिकत्वात् एवम् अपरिमाण वितस्ति इति सूत्रे परिमाणान्तस्य इति सूत्रे च परिमाणग्रहणेन कस्य ग्रहणं भवति नागेशः कथयति अत्र परिमाणग्रहणेन
उन्मान ग्रहणम अपि भवति, यथा अन्यस्य परिमाण से ग्रहणम भवति तथा उन्मान से अपि ग्रहणम भवति। अतएव गीप निषेधे विस्ताचित ग्रहणम द्वितीय शाण परियुदासश्च संगच्छति। तो गीप निषेधे विताचित अत्र यत् सूत्रम पूर्वम पठितम आसीत् अपरिमाण विस्ताचित कम्बलेभ्यो न तद्धित लुखि एतद् विषये एवं परिमाणांतसित सूत्र च परिमाण ग्रहणेन उन्मान ग्रहण गृह्यते। अतएव गीप निषेधे विस्ताचित ग्रहणम द्वितीय शाण परियुदासस्य संगच्छति। तो एवं भूता विचार है अत्र नागेशेन कृता। अग्रे तावत् भाष्य ग्रंथः वर्तते यदपुच्यते तदस्य परिमाणं संख्यायाः संज्ञा संघ सूत्राध्ययने श्विति विशेषणं न प्रकल्पते। तो एतस्य विचारः कथं भवितुम् अर्हेत्। यतोहि अत्र भाष्यकारः कथयति तदस्य परिमाणं संख्यायाः संज्ञा संघ सूत्राध्ययने श्विति इति विशेषणं अत्र न प्रकल्पते। तदा उच्यते आह अयम् परिमाणं या संख्या इति न च अस्ति संख्या परिमाणं तत्र विनयात् इयति विवक्षा तत्र वचनात् इयति विवक्षा अर्थात परिमाण रूपं या संख्या वर्तते। यतो हि सामान्येन संख्या परिमाणं न भवति किंतु वचनात् एतादृशी विवक्षा भवति यत् परिमाणं अपि तत्र संख्या अपि यत्र परिमाणत्वेन कथञ्चित् गृह्यते इत्यर्थः। अतएव अत्र कैयटः वदति रूढि परित्यागेन परिच्छेदकत्वमात्रम् आश्रयिष्यते। अत्र रूढिः परिमाण विषये भिन्न संख्या विषये भिन्न किंतु परिच्छेदकत्वं यथा परिमाणस्य तथैव संख्याय परिच्छेदकत्वं वर्तते। फलतः परिच्छेदकत्वधर्मेण परिमाणपदेन संख्याया अपि कदाचित् ग्रहणं भवति इति भाष्यकारस्य तात्पर्यं वर्तते। अतएव अत्र रूढि परित्यागेन परिच्छेदकत्वमात्रं आश्रयिष्यते इति कैयटः तात्पर्यम् आह। यद्यपि काचन एवं भूतापि संख्या तत्र शंका भवितुम् अर्हति नन्वयमपि अव्यभिचारात् संख्यायाः विशेषणम् अनर्थकम्। यतोहि इतर निवृत्ति मूलं विशेषणस्य तथा इतर व्यावृत्त्याभावात् तत्र विशेषणम् अनर्थकं भवति इति कश्चन शंकते। भाष्यकारः कथयति नैष दोषः प्रत्ययार्थस्य यदा परिच्छेदका संख्या तदा प्रत्ययो यथा स्यात् पञ्चको गोसंघः। अर्थात् प्रत्ययार्थस्य यदा परिच्छेदिका संख्या तदा प्रत्ययः यथा स्यात् यथा अत्र पञ्चकः गोसंघः यदा प्रत्ययार्थस्य परिच्छेदिका संख्या तत्र स्वरूपद्वयम् प्रत्ययार्थस्य परिच्छेदिका संख्या भवति प्रकृत्यर्थस्य परिच्छेदिका संख्या भवति अथवा अत्र प्रत्ययार्थस्य परिच्छेदिका संख्या भवति अत्र प्रत्ययार्थस्य यदा परिच्छेदिका संख्या तदा प्रत्यय यथा स्यात् पञ्चको गोसंघ इति यदा तु प्रकृत्यर्थस्य परिच्छेदिका तात्पर्यं किम् अस्ति अत्र स्वरूपद्वयम् आयतम् इयं संख्या प्रत्यर्थस्य परिच्छेदिका प्रकृत्यर्थस्य वा परिच्छेदिका यदा प्रकृत्यर्थस्य परिच्छेदिका भवति तदा संख्या अत्र पञ्चगावो अस्य संघस्य इति स्वरूपं तस्य उदाहरणत्वेन आयाति। यदा प्रत्यर्थस्य परिच्छेदिका संख्या भवति तदा तत्रैव प्रत्ययः यथा यथा पञ्चको गोसंघः इति एवं रूपेण प्रकरणद्वयं स्वरूपद्वयम् अत्र वर्तते। अत्र भाष्यकारः वदति तत्र क्षम्यताम्
कैयट बदति यदा तो प्रत्यर्थ से परिच्छेदिका संख्या भवति पंचगावो अस्य संघस्य इति तत्र मा भूत् संख्या परिमाण ग्रहणेन विशेष्यम्। अग्रे तावत् भाष्यकारस्य यत् कथनं वर्तते संख्यायाः इति च तत्र वक्तव्यम्। एतस्य तात्पर्यं कैयटः भवति लक्ष्य सिद्धये संख्या ग्रहणं तत्र अधिकं कर्तव्यम् इत्यर्थः। लक्ष्य सिद्धये एव शास्त्रस्य सत्त्वात् यया रीत्या लक्ष्य सिद्धि भवति तयैव रीत्या व्याख्यानं शास्त्रस्य करणीयम् इति सिद्धान्तः। प्रश्नः भवति किं पुनः इमे ठगादयः प्राग् अर्हात् भवन्ति। एते ठगादि प्रत्ययः अर्हात् प्राक् कथं भवन्ति। आहुसित अर्हेण सह भवन्ति। अत्र प्रकल्पद्वयम्। एते ठगादयः प्रत्ययः अर्हात् प्राक् भवन्ति अथवा तत्र अर्हार्थं क्रोडीकृत्य भवन्ति। तात्पर्यम् इदमस्ति यत् अर्हात् इत्यत्र यः आ वर्तते सः अभिविधौ वर्तते मर्यादायां वा वर्तते चेत् अत्र आङ् अभिविध्यर्थे वर्तते तर्हि अत्र अर्हेण सह अर्थात अरहम अभिव्याप्य ठगाधिकारक भवतुम अर्हे चेत् अत्र अर्हात् इति या अभवति सः मर्यादार्थे वर्तते तदा प्राक् अर्हात् इत्यर्थः भवति। अत्र यद् विकल्पद्वयम् अत्र उपस्थापितम् तत्र प्रत्येकं विकल्पे कः दोषः कः लाभः इति विचारः भवति इति धिया अत्र भाष्यकारः जिज्ञासते कश्चात्र विशेषः। उभयोः मतयोः अत्र विशेषः कः भवति। अत्र वार्तिककारः कथयति ठगादयः प्रागारः चेत् अर्हेः तद्विधिः अर्थात् ठगादयः प्राग् अर्हात् इत्युक्ते तर्हि अर्हे तद्विधिः प्राप्नोति। अर्हे ठगादयो विधेयः शतम् अर्हति शत्यः शतिकः सहस्रम् अर्हति साहस्रः साहस्रिकः एव अत्र दोषः स्यात्। वसने वचनासिद्धम् यह शतम अर्हति शतम तस्य वसनो भवति तत्र सोष्यांश वश्न भृतयः इत्येव तस्य सूत्रेण तस्य दिशा प्रश्नः भवति अत्र वश्न शब्दस्य किं तात्पर्यम्। यतो हि अत्र यः अर्थः आगतः यत् वसने वचनासिद्धम् तर्हि यत्र वसनपदार्थः कः वर्तते एतस्य विषये अत्र नागेशः कथयति वस्नः वस्त्रमूल्यम्। वस्नशब्दः वस्त्रमूल्यवाचि वर्तते। वसने बच्चा वचनासिद्धम् इति चेत् मांसौदनिकादिष्व अप्राप्ति ही। यदा वस्न विषये भवान वचनात् सिद्धं मन्यते तर्हि मांसौदनिकादिषु अत्र अप्राप्ति स्यात्। मांसौदनिकः अतिथिः श्वैतच्छत्रिकः कालायसूपिकः अत्रापि सर्वं स्यात्। तथा गुणानां परिप्रश्नः भवति किम् अयं ब्राह्मणः अर्हति। तत् ब्राह्मणः अर्हति ब्राह्मण्यम् इति स्यात्।
शतम अर्हति शत्यः शतिका सहस्रा नैशिकः इति सिद्ध्यति। एवमेव अत्र शतम अर्हति इत्युक्ते अत्र यत् प्रत्यय कृते शत्यः ठन् प्रत्यय कृते अत्र शतिकः अण प्रत्यय कृते सहस्रः पुनः तत्र अण प्रत्यय कृते सति अत्र सहस्र इति रूपं भवति। एवं अग्रे तावत् विचारः भवति यत् वसने वचनासिद्धम् इह यः शतम् अर्हति शतम् तस्य वसनः भवति। तत्र सोष्यांश वसनभृतयः इति यत् सूत्रं वर्तते तेनैव सूत्रेण एतस्य सिद्धि स्यात् इति अत्र विचार्यते। यतो हि अत्र यत् सूत्रं वर्तते सोष्यांश वश्न भृतयः एतस्य सूत्रस्य तात्पर्यं वर्तते यत् अत्र अंश वश्न प्रभृतयः शब्दाः ये सन्ति सः सोष्यांश इत्यर्थे अत्र तत्र अत्र भूय प्रत्यय किं नाम गुण प्रत्ययं लभन्ते यदा अत्र अंशो भागः वसनं मूल्यं भृतिर्वेदनं तो पंच अंशः वशनो भूतिर् वा अस्य इति विग्रहे अत्र पंच शब्दात् गुण प्रत्यय कृते सति पंचकः इति रूपं जायते। एवम् अत्र एतस्मिन् सूत्रे अर्थात् सोष्यांशवसवृत्तिः इति सूत्रेण अत्र सिद्धिः स्यात् एतस्य तात्पर्यं किं वर्तते। एतस्य विषये भाष्यकारः वदति वसने वचनासिद्धमिति चेत् मांसौदानिकादिषु अप्राप्तिः वसनवचनात् अत्र सिद्धं मन्यते सिद्धिं मन्यते तर्हि मांसौदानिकादिषु शब्देषु कथं सिद्धिः स्यात्। उच्यते एतस्मिन् विषयेपि यत् वसने वचनासिद्धमिति चेत् मांसौदनिकादिषु अप्राप्तिः मांसौदनिकः अतिथिः श्वैतच्छत्रिकः काल एव रूपेण अत्र कालाय सूपिकः कलाय सूप इत्यस्य तत्र गुणानां प्रश्नः भवति कि वयं ब्राह्मणो अर्हति अत्र गुणविषये प्रश्नः भवति। एवं शतम् अर्हति तो शतम् अर्हति शत्यः शतिकः सहस्रः नैकिकः नैशिकः इति भवति। एवं अग्रे तावत् विचारं विदधाति भाष्यकारः अर्हात् चेत् भोजनादिषु अतिप्रसङ्गः
अर्हात चेत भोजनादि श्रोति प्रसंग भवति, भोजनम अर्हति पानम अर्हति अत्रापि तत्र भोजनादिषु अत्र एतस्य परिमाण शब्दस्य प्रयोग से किमुच्यते भोजनादिषु अति प्रसंग प्रश्न भवति यदा छेदादिभ्यः इत्युच्यते यथा छेदादिभ्यः यदा प्रत्ययः तदा तत्र भोजनादिषु अति प्रसंग अवश्यम औषणादिकादि कार्यम योग विभाग कर्तव्य तत्र मांसौदनादि विषये अत्र तथा प्रतिषेध वक्तव्य तस्मिन् क्रियमाणे भोजनादि से अति प्रसंगा भवति किमुक्तम उक्तम इति अविधानात् इति अनविधानात् भोजनादिषु अति प्रसंगः न भवति अथवा योग विभागः न करिष्यते। एवं अग्रे तावत् उच्यते कथम मांसौदनिकः अतिथिः श्वेतच्छत्रिकः कलाय सूपिकः इति प्रयोग कथं भवति अत्र भाष्यकारः कथयति अस्मिन् दीयते अस्मा इति च एवम् एतस्य अथवा पुनः सन्तु प्रागर्हात् अर्थात् अर्हात् प्राक् एव ते प्रत्ययः भवति ननु चोक्तं ठगादयः अत्र किमस्ति अत्र एतद् विषये यदुक्तं वर्तते यत् अत्र अर्हात् चेत् अर्हात् चेत् भोजनादिषु अति प्रसंगा भवति भोजनम् अर्हति पानम् अर्हति अत्रापि द्वेषः स्यात् अत्र भोजनादिषु अति प्रसंगः इति कथ अर्थात् यदा छेदादिभ्यः इत्युच्यते अवश्यं मौसादनिकाद्यर्थं योगविभागः स्वीकरणीयः। एवम् अग्रे तावत् उच्यते अवश्यं मांसौदनिकाद्यर्थं योगविभागः कर्तव्यः मांसौदनिकादि शब्दस्य सिद्ध्यर्थम् अत्र योगविभागः करणीयः। तत्र योगविभागः कीदृशः भवति अत्र तदर्हति इति पूर्वम् अनन्तरं छेदादिभ्यो नित्यम् तस्मिन् क्रियमाणे भोजनादिषु अतिप्रसङ्गः भवति तदा उच्यते किम् अनविधानात् न भवति अनविधानात् भोजनादिषु अतिप्रसङ्गः न भवति एवम् अग्रे उक्तम् उक्तं वा अर्थात् तत्र विचारः पूर्वं सञ्जातः किम् उक्तं वर्तते अनविधानादिति अनविधानात् भोजनादिषु अतिप्रसङ्गः न भवति अर्थात् तत्र सूत्रं न प्रवर्तते अथवा योगविभागः करिष्यते कथं मांसौदनिकः अतिथिः श्वेतच्छत्रिकः कालाय सूपिकः एतानि अत्र विशेषणानि सन्ति अस्मिन् दीयते अस्मा इति च उचितम् एवम् अग्रे तावत् उच्यते एतस्मिन् विषये एव अग्रे तावत् उच्यते यत् अनविधानात् भोजनादिषु अति प्रसङ्गः न भवति अथवा योगविभागः न करिष्यते कथं मांसौदनिकः अतिथिः श्वेतच्छत्रिकः कालासूचिकः एतेषां शब्दानां साधुत्वविधिः कथं स्यात् तदा उच्यते अस्मिन् दीयते अस्मा इति च एवमेतत्सिद्धम् अस्मिन् दीयते अस्मै दीयते अनेनैव सिद्धिः स्यात् अथवा पुनः सन्तु प्राक् अर्हात् अर्थात् अर्हात् प्राक् एव एतत्सूत्रस्य अधिकारः कल्प्यते न चोक्तं ठगादयः प्राग् अर्थाः तत्र विचारः करणीयः तदा उच्यते न चोक्तं ठगादयः प्राग्रहः चेत् अर्हे तद्विधिः तदा उच्यते परिहृतम् एतत् अर्थात् एतस्य परिहारः सञ्जातः
वशने वचनासीद अर्थात वस्न विषय अत्र सूत्रम चरितार्थम भवति ननु चोक्तम वसने वचनासीदम चेत उन्मासादिकादिष्वपि अभ्युक्ते एवं एतद् विषये कथितम् यत् वचनासिद्धमिति तत्र पुनः शंका भवति ननु चोक्तम् वस्त्रे वशने वचनासिद्धमिति चेत् मीमांसौ दनिकादि की तत्र दिशि अपचिताम एवं अत्रोच्यते यत मौषादनिकादिषु तत्र अप्राप्तिः इत्थं गुणानां परिप्रश्नः भवति किमयं ब्राह्मणः अर्हति शतम् अर्हति शत्यः अर्हति शतिकम् अर्हति एवं रूपेण एतस्य प्रसंगस्य तत्र स्थितिर्भवति इत्यर्थः एवमेव अग्रेपि अत्र उच्यते अस्मिन् दीयते अस्मै वा इति दीयते उभयत्र अत्र कार्यं प्रवर्तते तो एवं गुणानां परिप्रश्नः भवति कियं ब्राह्मणः अर्हति शतम् अर्हति अत्र शत्यः इति प्रयोगः ब्राह्मण्यः इति प्रयोगः तत्र एतस्मिन् विषये ध्यातव्यो वर्तते अतेव अत्र ब्राह्मणः अर्हति शतम् अर्हति शत्यः शतिकः सहस्रः नैष्कः इत्यादि प्रयोगाः अपि अत्र साधिताः जनैः तत्र एतैः सर्वैः विचारकैः इत्थं भाष्यकारेण अत्र एतत् विवरणम् अत्र दत्तम् अग्रे तत्र कथयति अस्मिन् दीयते अस्माच एवमेतत् सिद्धम् अर्थात् उभयावस्थामपि तत्र सिद्धं भवति एवम् अग्रे सूत्रं वर्तते असमासे निष्कादिभ्यः असमासे निष्कादिभ्यः इति सूत्रस्य व्याख्यानम् अत्र करोति नागेशभट्टः आर्हात् इत्येव अर्थात् आर्हात् इत्यर्थे एव एतत् सूत्रमपि कार्यं करोति निष्कादिभ्यः इति शब्देन इति शब्देभ्यः सा निष्कादिगणपठितेभ्यः शब्देभ्यः असमासेपि ठक् प्रत्ययः भवति आर्हीयेषु अर्थेषु अत्र एतत् सूत्रं ठयः अपवादः भवति तेन अत्र निष्के भवः एवं तत्र निष्कम् अर्हति इति नैष्कम् पाणिम् अर्हति इति पाणिकम् एवम् एते प्रयोगाः सिद्ध्यन्ति अग्रे तावत् तत्र लिखितं वर्तते असमासः अर्थात् समासविषये न भवति विग्रहावस्थामेव एतत् कार्यं भवति यथा परं नैष्कम् अपरैष्कम् एवम् एते उदाहरणानि अत्र एतानि उदाहरणानि तत्र दत्तानि एतत् सूत्रं ठञ् प्रत्ययस्य बाधते नैषिकं पाणिकं वक्पादिकं तत्र अत्र विचारः भवति नैषिकम् इति विषये पाणिकम् इति विषये तु निष्कशब्दात् पाणिशब्दात् अत्र प्रत्ययकृते सति ठञ् प्रत्ययकृते सति नैषिकं पाणिकम् इति भवति एवं अत्र पुनः प्रश्नः भवति असमासे इति किं परं नैषिकम् उत्तमं नैषिकम् ठयेव प्रत्ययः भवति परिमाणान्तस्य इति उत्तरपदवृद्धिः अत्र जायते अथ किमर्थम् असमासस्य असमासे इत्युच्यते एतद्विषये उच्यते किम तत्र यावता ग्रहणवता प्रातिपदिकेन तदन्तविधिः प्रतिषिध्यते अर्थात् ग्रहणादेव
ग्रहणवता प्रातिपदिक तदन विधिर्नास्ति यायम नियम तत्र प्रवृत्ते निष्कादिषु असमास ग्रहणस्य तत्र स्थितिर्भवति। अग्रे तावत् उच्यते किमर्थम असमास इत्युक्ते यावता ग्रहणवता प्रातिपदिक तदन विधि प्रसिद्धते निष्कादिषु असमास ग्रहणम ज्ञापकम पूर्वत्र तदन्तस्य अप्रतिषेधस्य कृतयतो उगादिभ्यो यत् इस सूत्रेण अतनियत प्रत्यय कृतः भवति। तो एवं अग्रे तावत् उच्यते यत् निष्कादिषु असमास ग्रहणमत्र ज्ञापकं भवति पूर्वत्र तदन्तस्य अप्रतिषेधस्य उगवादिभ्यो इति सूत्रण यत् प्रत्यय कृते सति तु गव्यम सुगव्यम अतिगव्यम अतिसुगव्यम एवं एते प्रयोगा सिद्ध्यन्ते। विभाषा हविरपूपादिभ्य इति वार्तिकं वर्तते तेन अपूपादि शब्देन विकल्पात् तत् विकल्पेन छ छ प्रत्यय भवति। तावत् अत्र यथा अत्र पूर्वम् उक्तम् यत् विभाषा हरिरपूपादिभ्य इति सूत्रम् यत् अपूप्यादिकं वर्तते एतस्य सर्वस्य विषय अत्र उच्यते अपूप्यम् अपूर्वीयम् यथा पूप्यम् तत्र यवागुपीयम् एवं रूपेण अत्र उच्यते। अत्र एवमेव शरीरावद्यादि यत् प्रत्ययः तत्रापि अत्र दन्त्यं राजदन्त्यम् इत्येवादि एतेषां समेषां शब्दानां सिद्धिर्भवति। इतः उत्तरं च संख्यापूर्वपदानां तदन्तविधि इष्यते पारायण तत्र पारायण तुरायण चन्द्रायणं वर्तयति इति सूत्रेण अत्र प्रत्यय सति द्वैपारायणिकः त्रैपायरणिकः लुगान्तायास्तु प्रकृतिर्नेष्यते एवं स्वरूपेण एतस्य व्याख्यानम् अत्र कृतं वर्तते। अग्रे तावत् लुगान्तायास्तु प्रकृतिर्नेष्यते या लुगान्ता या प्रकृतिः वर्तते तस्मादपि प्रकृतेः कार्यो न भवति तस्यादपि तस्या अपि प्रकृतेः कार्यो न भवति इति रीत्या अत्र उच्यते। तो अग्रे एतद् विषये उच्यते यत् द्वाभ्यां शूर्पाभ्यां द्वौ शूर्पारायणकौ तत्र विचारः करणीयः वर्तते किन्तु अत्र यत् यः प्रयोगः अत्र वर्तते लुगविषयकः द्वाभ्यां शूर्पाभ्यां कृत्वा द्विशूर्पम् अत्र लुग् भवति एवं त्रिभिः शूर्पभिः क्रियते एवमेव अत्र द्विशूपेण क्रीतम् इति विषये तदन्तविधिप्रतिषेधात् शूर्पादेनत्र सूत्रेण अय प्रत्ययः न भवति अपि तु सामान्यविशिष्टच्छेदधर्मेण अत्र शूर्पादेनत्र इत्यत्र अय न भवति। तो एवं अग्रे तत्र विचारः जातः यत् सामान्य विधिः तिष्ठन्नेव अत्र ज्ञापिता भवति। तो इत्थं द्विशूर्पेण क्रीतम् इत्यदन्तविधिप्रतिषेधात् शूर्पादन्यतरस्याम् इति सूत्रेण अत्र अञ् प्रत्ययः न भवति सामान्यविहितः ठञ् प्रत्ययः एव भवति तेन द्विशीर्पिकम् इति प्रयोगः अत्र निष्पद्यते। अग्रे तावत् काशिकाकारः अत्रैव वदति यत् ठञः द्विगुं प्रत्ययनिमित्तत्वात् लुगभावः ठञ् तत्र प्रत्ययनिमित्तः भवति द्विगुसमासस्य कृते। तो एवम् अग्रे उच्यते तथा चोक्तं प्राग्वते संख्यापूर्वपदानां तदन्तग्रहणम् अलुकि अत्र निष्कादिगणे निष्कपणपादमाशवाहद्रोणषष्ठी एते निष्कादयः शब्दाः एतस्मिन् गणे पठिताः सन्ति।
भाष्यकार यदति तत्कथयति पूर्व अयमेव प्रश्न जागर्ति भाष्यकार वतेन असमास इति किम असमास इत्यस्य किम प्रयोजनं वर्तते तत्र उत्तरम अपि दत्तं परम निष्केण कृतम परम नैष्ठिकम अत्र दोषस्य अत्र समासः वर्तते नहि तदस्ति अत्र एव अत्र अतएव अत्र प्रयोगोपि दत्ता परम परमुनि निष्केण कृतम अत्र परम निष्केण कृतम परम नैष्ठिकम इति उदाहरणवत्र एतस्य भवति असमासस्य उच्यते नहि तदस्ति निष्क शब्दात् प्रत्ययः विधीयते तत्र कः प्रसंगः यत् परम यत् परम निष्कादयः निष्कादात् स्यात् अतः नैष प्राप्नोति नार्थ प्रसिद्धस्य एवम् अत्र अग्रेपि विचारः भूयान् वर्तते अत्रैव समय अभावात् अत्र विचारः अत्रैव विरम्यते अग्रे तत्र पुनः विचारः अपरदिने भवति सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।